Why వేదాః, వేదములు అనంతమైనవి, వేదసారం ఇంకా అనంతం. మరి ఈ స్వల్ప సమయంలో ఆయన ఇబ్బంది పెట్టినందుకు అన్యదా భావించవద్దు. ఈ వేద శాస్త్రాల అభివృద్ధి కోసం ఇతోధికంగా వారి వారి ఇవ్వదలిచినటువంటి వారు అక్కడ రేమిళ్ళ వెంకటేశ్వర గారు ఉన్నారు. వారి దగ్గర బయట ఉన్నారట. ఆ వారి దగ్గరికి వెళ్ళి తప్పనిసరిగా ఈ వేదశాస్త్ర అభివృద్ధి కోసం వారు చేసేటువంటి సహాయ సహకారాలు ప్రతి ఒక్కరిని అందించవలసిందిగా కోరుతున్నాం. ముఖ్యంగా వేదార్థ ఉపన్యాసాలు అని కాదు, మా గురువుగారి యొక్క లక్ష్యం ఏంటంటే నేను వేదం చదువుకున్నాను, వేద పురుషుల్ని గౌరవించాలి, ఈ సమాజంలో వేదాన్ని శాస్త్రానికి ఎప్పటి వరకు గౌరవం ఉంటుందో అప్పటి వరకు ఈ లోకం అంతా కూడా సుభిక్షంగా ఉంటుందని వారి యొక్క ఉద్దేశం. అంచేతనే ఈ కృష్ణాష్టమి సభలు ఇంతమంది వేద పండితులు పిలిచి ఏదో ఒక అరగంట ఘనస్వస్తి చెప్పించాలని కాదు, ఈ ప్రాజెక్టుకి ఎంతో శ్రమ పడుతూ ఉంటారు వెనకాల. ఈ 2 గంటల ఉపన్యాసము సభ కోసం చాలా రోజులు చాలామంది శ్రమపడేటువంటి కాలం, ఆ కాలం అంతా మీకు వినియోగిస్తున్నారని మీరు ప్రతి ఒక్కరూ తెలుసుకోవాలి. ఇక్కడ ఇప్పుడు ఘనస్వస్తి చెప్పవలసిందిగా నడిపించవలసిందిగా మన కడియాల వారిని కోరుతున్నాం. ఇప్పుడు మరి అందరూ కూడా నిశ్శబ్దంగా ఉండి ఆ యొక్క శబ్దాలు మనం విన్నట్లయితే మీరు ఇక్కడికి వచ్చినటువంటి పుణ్యం మీకు లభిస్తుంది. తప్పనిసరిగా వేద ఘనస్వస్తిని అందరూ విని ఆనందించండి. ఎవరు వేరే వేరే రకాల సౌండ్స్ అటువంటివి ఎవరు పెట్టకూడదు. అందరూ కూడా మరి భక్తి శ్రద్ధలతో వినవలసిందిగా కోరుతున్నాం. ఘనపాఠీలందరూ కూడా సన్నద్ధులుగా ఉండాలని ప్రార్థిస్తున్నాం. ఓం ప్రజాపతిర్వాచ సత్యమపశ్యత్ తేన why సార్థాత్ ఏతద్వై వాచః సత్యం అర్థాత్తేవ అథో య ఏవం విద్వానభిచరతి భూరిత్యాహ భవైత్యాహ లోకే ప్రతిష్టతి సుమనిత్యాహ ఏవ లోకే ప్రతిష్టతి త్రిభిరక్షరైర్గార్హపత్యమాదధాతి ఇమే లోకా విశ్వే వైనం లోకేషు ప్రతిష్ఠితమాధత్తే పంచభిరాహవనీయం స్వర్గాయ వా ఏష లోకాయాధీయతే స్వర్గ ఏవాస్మి లోకే వాచః సత్యగో సర్వమాప్నోతి గార్హపత్యమాదధాతి పంచభిరాహవనీయం సంపద్యంతే అష్టాక్షరా గాయత్రీ యత్రోగ్నిః యావానేవాగ్నిః ప్రజాపతిః ప్రజా అసృజత ప్రాచీరాగన్నాభ్యో జ్యోతిరగృహ్ణాత్ పశ్యంతేః ప్రజా అభిసమావర్తంత ఉపరి ఆగ్నిముద్గృహ్ణీయాదుద్ధరన్నో జ్యోతిరేవ పశ్యంతేః ప్రజా యజమానమభిసమావర్తంతే ప్రజాపతే రక్ష్యశ్వయత్ తదశ్వో భవత్ ఏష why ప్రజాపతిః ప్రాజాపత్యోశ్వః సమేవ చక్షుః పశ్యన్ ప్రజాపతిరనోదేతి యదశ్వః దాతానేవ భ్రాతృవ్యాన్ ప్రణుదతే నిశ్యమాణానేవ ప్రతినదతే గార్హపత్య ఆహవనీయం సోऽశ్వః పూర్వవాడ్ భూత్వా పూర్వవాహః పూర్వవాట్త్వం విభక్తిరేవైనయోः సా యదుపర్యుపరిశిరో హరేత్ శిరో హరతి. कियत्यग्रे हरते त्रय इमे लोकाः लोकेषु प्रतिष्ठितमाधत्ते प्रजापतिरग्निमसृजत प्रमाधक्ष्यतीति तस्य त्रेधा महिमानं व्यौहत् या अप्रदाहागा त्रेधाग्निराधीयते ज्ञानमेवास्य तद्व्योहति शान्त्या प्रदाहाय परावर्तयति महिमानमेवास्य सन्दधाति सर्वा एषः यदश्वः रुद्रः यदग्निः तस्य पदेऽग्निमादध्यात् रुद्राय पशूनपि दध्यात् पशुर्यजमानस्य यन्नाक्रमयेत् अवरुद्धा अस्य पशवः स्युः शाश्वताक्रमयेत् हितस्याग्नेरङ्गारा अभ्यववर्तेरन् अवरुद्धा अस्य पशवो भवन्ति रुद्रायापि दधाति त्रीणि हवेगुंषि निर्वपति राज एव विक्रान्तं यजमानो न विक्रमते अग्नये पवमानाय ये पावकाग अग्नये शुचये ये पवमानाग निर्वपति पुनात्येवैनम् ये पावकाग भूत एवास्मिन्नन्नाद्यं दधाति ये शुचये ब्रह्मवर्चसमेवास्मिन्नुपरिष्टाद्दधाति। यदग्निमुद्धरति तस्मिन् यस्य तथा विधे दुह्वते देवास्याग्निहोत्रगोहतं भवति निहितो धूपायञ्चेते रास्तर्क्यग्निः तस्मिन् यस्य तथा विधे जुह्वते देवास्याग्निहोत्रगोहतं भवति प्रथममिद्धमर्चिरालभते आदित्यास्तर्क्यग्निः तस्मिन् यस्य तथा विधे जुह्वते येष्वेवास्याग्निहोत्रगोहतं भवति सर्व एव सर्वश इद्धादीप्तो भवति विश्वे देवास्तर्क्यग्निः तस्मिन् यस्य तथा विधे जुह्वते येष्वेवास्य देवेष्वग्निहोत्रगोहतं भवति तरामर्चिरुभावैति रोहिणीकेव भवति रस्तर्क्यग्निः तस्मिन् यस्य तथा विधे जुह्वते एवास्याग्निहोत्रगोहतं भवति अङ्गारा भवन्ति भ्योऽङ्गारेभ्योऽर्चुरुदेति प्रजापतिस्तर्क्यग्निः यस्य तथा विधे जुह्वति प्रजापतावेवास्याग्निहोत्रगोहतं भवति अङ्गाराभ्यो हन्ते ब्रह्मतर्क्यग्निः यस्य तथा विधे जुह्वति ब्रह्मण्येवास्याग्निहोत्रगोहतं भवति रुद्रेष्वादित्येषु विश्वेषु देवेषु इन्द्रे प्रजापतौ ब्रह्मन् परिवर्गमेवास्यैतासु देवतासु हुतं भवति यस्यैवं विदुषाग्निहोत्रं जुह्वति तेन देवं वेद यां प्रथमामिष्ट इष्टकामुपदधाति तया लोकमभिजगति अथो या अस्मिन् लोके देवताः गोसायुज्यगोसलोकतामाप्नोति यां द्वितीयामुपदधाति अन्तरिक्षलोकन्दयाभिजयति अथो या अन्तरिक्षलोके देवताः गोसायुज्यगोसलोकतामाप्नोति यां तृतीयामुपदधाति तया लोकमभिजगति अथो या अमुष्मिन् लोके देवताः गोसायुज्यगोसलोकतामाप्नोति अथो या अमोरितरा 18 एवामी उरवश्च वरीया गुंसश्च लोका तानेव ताभिरभिजयति चारो हवा अस्योरुष च वरीयस्सु च लोकेषु भवति योऽग्निन्नाचिकेतं चिनुते चैनमेवं वेद संवत्सरो वा अग्निर्नाचिकेतः वसन्तः शिरः ग्रीष्मो दक्षिणः पक्षः उत्तरः शरत्पुच्छम् कर्मकाराः होरात्रेषदरुद्रीयम् पर्जन्योपसोर्धारा यथा वै पर्जन्यः सुवृष्टं मृष्ट्वा ताभ्यः सर्वान् कामान् सम्पूरयति एवमेव स तस्य सर्वान् कामान् सम्पूरयति। निन्नाचिकेतञ्चिनुते। नाचिकेतञ्जनुते चैनमेवं वेद वत्सरो वा अग्निर्नाचिकेतः अस्य वसन्तः शिरः ग्रीष्मो दक्षिणः पक्षः पुरुषाः पुच्छम् शरदुत्तरः पक्षः हेमन्तो मध्यम् पूर्वपक्षाश्चितयः अपरपक्षाः पुरीषम् अहोरात्राणीष्टका एषमावसोऽग्निरग्निमयः पुनर्नवः मयो ह वै पुनर्नवो भूत्वा स्वर्गं लोकमेति यस्य सागुज्यं योऽग्निर्नाचिकेतं चिनुते चैनमेवं वेद पुरुषो वै यज्ञः प्रजापतिः यदश्वे पशोन्नियुञ्जन्ति देव तद्यज्ञं प्रयुङ्क्ते अश्वन्तो परं गोमृगम् आनग्निष्ठमालभते सेनामुखमेव तत्सद्गुष्यति राजमुखं भीष्मं भावुकम् आज्ञेयं कृष्णग्रीवं पुरस्ताल्ललाटे पूर्वाग्निमेव तं कुरुते पूर्वाग्निं पुरस्तात् स्थापयन्ति उष्णमन्वञ्जम् अन्नं वै पूषा पूर्वाग्नावाहार्यमाहरन्ति ऐन्द्रपोष्णमुपरिष्टान् वैराजन्योन्नं पूषा अन्नाद्येनैवैनमुभयतः परिगृह्णाति राजन्योन्नादो भावुकः आग्नेयो कृष्णग्रीवौ बाहुवाः बाहुवोरेव वीर्यं धत्ते तस्माद्राजन्यो बाहुबली भावुकः राष्ट्रौ लोमशसख्यौ सख्य सख्योरेव वीर्यं धत्ते राजन्य ऊरुबली भावुकः पृष्ठौ बारहत्पत्यो पृष्ठे वर्चसमेवोपरिष्टात् धत्ते अथो कवचे एवैते अभितः पर्योहते राजन्यः सन्नद्धो वीर्यं करोति धात्रे पृषादरमधस्तात् अथो इयं वै धाता अस्यामेव प्रतितिष्ठति शौर्यं वलक्षं पुच्छे सेधमेव तं कुरुते तस्मादुत्सेधं भजे प्रजा अभिसद्गुश्रयन्ति घन ॐ यद्वै वै यद्यद्वै होता होता वै यद्यद्वै होता वै होता होता वै वै होता ध्वर्युमध्वर्यगुं होता वै वै होता ध्वर्युम् होता धर्यमद्धर्यगो होता होता धर्यमभ्याः पयतेभ्याः पयते धर्यगो होता होता धर्यमभ्याः पयते धर्युमभ्याः पगतेभ्याः पगते धर्युमद्धर्युमभ्याः पगते वज्रं वज्रमभ्याः पगते धर्युमद्धर्युमभ्याः पगते वज्रम् अभ्याः पयते वज्रं वज्रमभ्याः पयतेभ्याः पयते वज्रमेनमेनं वज्रमभ्याः पयतेभ्याः पयते वज्रमेनम् भ्याह्वयत इत्यभि आह्वयते वज्रमेनमेनं वज्रं वज्रमेनमभ्याभ्येनं वज्रं वज्रमेनमभि नमभ्या अभ्येनमेनमभिप्रप्राभ्येनमेनमभिप्र अभिप्रप्राभ्यभिप्रवर्तयति वर्तयति प्राभ्यभिप्रवर्तयति वर्तयते वर्तयते प्रप्रवर्तयत्युत्थशा उत्थशा वर्तयते प्रप्रवर्तयत्युत्थशा वर्तयत्युत्थशा उत्थशा वर्तयति वर्तयत्युत्थशा इतीत्युत्थशा वर्तयति वर्तयत्युत्थशा इति उत्थशा इत्युत्थशाः आह प्रातः सवनं प्रातः सवनमाहाः प्रातः सवनं प्रतिगीर्य प्रतिगीर्य प्रातः सवनमाहाः प्रातः सवनं प्रतिगीर्य प्रातः सवनमिति प्रातः सवनम् प्रतिगीर्येति प्रतिगीर्या। एतान्येतानि। त्रीण्यक्षराण्यक्षराण्येतानि त्रीणि त्रीण्यक्षराणि एतान्यक्षराण्यक्षराण्येतान्येतान्यक्षराणि त्रिपदा त्रिपदाक्षराण्येता एतान्यक्षराणि त्रिपदा अक्षराणि त्रिपदा त्रिपदाक्षराण्यक्षराणि त्रिपदा गाधत्री गाधत्री त्रिपदाक्षराण्यक्षराणि त्रिपदा गाधत्री त्रिपदा गायत्री गायत्री त्रिपदा त्रिपदा गायत्री गायत्रं गायत्रं गायत्री त्रिपदा त्रिपदा गायत्री गायत्रं त्रिपदेति गायत्री गायत्रं गायत्रं गायत्री गायत्री गायत्रं प्रातः सवनं गायत्रं गायत्री गायत्री गायत्रं प्रातः सवनं गायत्रं प्रातः सवनं गायत्रं गायत्रं प्रातः सवनं गायत्र्या गायत्र्या प्रातः सवनं गायत्रं गायत्रं प्रातः सवनं गायत्र्या प्रातः सवनं गायत्र्या गायत्र्या प्रातः सवनं गायत्र्यैवैव गायत्र्या प्रातः सवनं गायत्र्यैव प्रातः सवनमिति प्रातः सवनं गायत्र्यैवैव गायत्र्या गायत्र्यैव प्रातः सवने प्रातः सवन एव गायत्र्या गायत्र्यैव प्रातः सवने प्रातः सवने प्रातः सवन एवैव प्रातः सवने वज्रं वज्रं प्रातः सवन एवैव प्रातः सवने वज्रं प्रातः सवने वज्रं वज्रं प्रातः सवने वज्रमन्तरन्तर्वज्रं प्रातः सवने वज्रमन्तः सवन इति प्रातः सवने वज्रमन्तरन्तर्वज्रं वज्रमन्तर्धत्ते धत्तेऽन्तर्वज्रं वज्रमन्तर्धत्ते धत्ते धत्तेऽन्तरन्तर्धत्त उक्थमुक्थं धत्तेऽन्तरन्तर्धत्त उक्थं धत्त उक्थमुक्थं धत्ते धत्त उक्थं वाचि वाच्युक्थं धत्ते धत्त उक्थं वाचि उक्थं वाचि वाच्युक्थमुक्थं वाचीतीति वाच्युक्थमुक्थं वाचीति वाचीतीति वाचि वाचीत्याहाहेति वाचि वाचीत्याह हेतीत्याह माध्यन्दिनं माध्यन्दिनमाहेतीत्याह माध्यन्दिनम् आह माध्यन्दिनं माध्यन्दिनमाहाह माध्यन्दिन गोसवन गोसवनं माध्यन्दिनमाहाह माध्यन्दिन गोसवनं माध्यन्दिन गोसवन गोसवनं माध्यन्दिनं माध्यन्दिन गोसवनं प्रतिगीर्य प्रतिगीर्य सवनं माध्यन्दिनं माध्यन्दिन गोसवनं प्रतिगीर्य सवनं प्रतिगीर्य प्रतिगीर्य सवन गोसवनं प्रतिगीर्य चत्वारि चत्वारि प्रतिगीर्य सवन गोसवनं प्रतिगीर्य चत्वारि प्रतिगीर्य चत्वारि चत्वारि प्रतिगीर्य प्रतिगीर्य चत्वार्येतान्येतानि चत्वारि प्रतिगीर्य प्रतिगीर्य चत्वार्येतानि प्रतिगीर्येति प्रतिगीर्य चत्वार्येतान्येतानि चत्वारि चत्वार्येतान्यक्षराण्यक्षराण्येतानि चत्वारि चत्वार्येतान्यक्षराणि एतान्यक्षराण्यक्षराण्येतान्येतान्यक्षराणि चतुष्पदा चतुष्पदाक्षराण्येतान्येतान्यक्षराणि चतुष्पदा अक्षराणि चतुष्पदा चतुष्पदाक्षराण्यक्षराणि चतुष्पदा त्रिष्टुप् त्रिष्टुप् चतुष्पदाक्षराण्यक्षराणि चतुष्पदा त्रिष्टुप् चतुष्पदा त्रिष्टुप् त्रिष्टुप् चतुष्पदा चतुष्पदा त्रिष्टुप् त्रैष्टुभं त्रैष्टुभं त्रिष्टुप् चतुष्पदा चतुष्पदा त्रिष्टुप् त्रैष्टुभं चतुष्पदेति चतुः पदा त्रिष्टुप् त्रैष्टुभं त्रैष्टुभं त्रिष्टुप् त्रिष्टुप् त्रैष्टुभं माध्यन्दिनं माध्यन्दिनं त्रैष्टुभं त्रिष्टुप् त्रिष्टुप् त्रैष्टुभं माध्यन्दिनं त्रैष्टुभं माध्यन्दिनं माध्यन्दिनं त्रैष्टुभं त्रैष्टुभं माध्यन्दिन गोसवन गोसवनं माध्यं त्रैष्टुभं त्रैष्टुभं माध्यन्दिन गोसवनं माध्यन्दिन गोसवन गोसवनं माध्यन्दिनं माध्यन्दिन गोसवनं दृष्टुभा दृष्टुभा सवनं माध्यन्दिनं माध्यन्दिन गोसवनं दृष्टुभा सवनं दृष्टुभा त्रिष्टुभा सवन गोसवनं दृष्टुभैवैव त्रिष्टुभा सवन गोसवनं दृष्टुभैव त्रिष्टुभैवैव त्रिष्टुभा त्रिष्टुभैव माध्यन्दिने माध्यन्दिन एव त्रिष्टुभा। त्रिष्टुभैव माध्यन्दिने एव माध्यन्दिने एवैव माध्यन्दिने सवने सवने माध्यन्दिन एवैव माध्यन्दिने सवने माध्यन्दिने सवने सवने माध्यन्दिने माध्यन्दिने सवने वज्रं वज्रगो सवने माध्यन्दिने माध्यन्दिने सवने वज्रं सवने वज्रं वज्रगो सवने सवने वज्रमन्तरन्तर्वज्रगो सवने सवने वज्रमन्तः वज्रमन्तरन्तर्वज्रं वज्रमन्तर्धत्ते धत्तेऽन्तर्वज्रं वज्रमन्तर्धत्ते धत्ते धत्तेऽन्तरन्तर्धत्त उक्थमुक्थं धत्तेऽन्तरन्तर्धत्त उक्थम् उक्थमुक्थं धत्ते धत्त उक्थं वाचि वाच्युक्थं धत्ते धत्त उक्थं वाचि। त्रिपदा गायत्री गायत्री त्रिपदा त्रिपदा गायत्री गायत्रं गायत्रं गायत्री त्रिपदा त्रिपदा गायत्री गायत्रं त्रिपदेति त्रिपदा गायत्री गायत्रं गायत्रं गायत्री गायत्री गायत्रं प्रातः सवनं गायत्रं गायत्री गायत्री गायत्रं प्रातः सवनं गायत्रं प्रातः सवनं गायत्रं गायत्रं प्रातः सवनं प्रातः सवने प्रातः सवने प्रातः सवनं गायत्रं गायत्रं प्रातः सवनं प्रातः सवने सवनं प्रातः सवने प्रातः सवने प्रातः सवनं प्रातः सवनं प्रातः सवन एवैव प्रातः सवने प्रातः सवनं प्रातः सवनं प्रातः सवन एव प्रातः सवनमिति प्रातः सवनं प्रातः सवन एवैव प्रातः सवने प्रातः सवन एव प्रतिगणे प्रतिगणे एव प्रातः सवने एव प्रतिगणे सवन इति प्रातः सवने एव प्रतिगणे प्रतिगर एवैव प्रतिगणे छन्दागोसि छन्दागोसि प्रतिगर एवैव प्रतिगणे छन्दागोसि प्रतिगरे छन्दागोसि छन्दागोसि प्रतिगरे प्रतिगरे छन्दागोसि सगोसं छन्दागोसि प्रतिगरे प्रतिगरे छन्दागोसि सं प्रतिगर इति प्रतिगरे छन्दागोसि सगोसं छन्दागोसि छन्दागोसि सम्पादयति पादयति सञ्छन्दागोसि छन्दागोसि सम्पादयति सम्पादयति पादयति सगो सम्पादयत्यथो अथो पादयति सगो सम्पादयत्यथो पादयत्यथो अथो पादयति पादयत्यथो तेजस्तेजोऽथो पादयति पादयत्यथो तेजः अथो तेजस्तेजोऽथो अथो तेजो वै वै तेजोऽथो अथो तेजो वै अथो इत्यथो तेजो वै वै तेजस्तेजो वै गायत्री गायत्री वै तेजस्तेजो वै गायत्री वै गायत्री गायत्री वै वै गायत्री तेजस्तेजो गायत्री वै वै गायत्री तेजः गायत्री तेजस्तेजो गायत्री गायत्री तेजः प्रातः सवनं तेजो गायत्री गायत्री तेजः प्रातः सवनं तेजः प्रातः सवनं तेजस्तेजः प्रातः सवनं तेजस्तेजः प्रातः सवनं तेजस्तेजः प्रातः सवनं तेजः प्रातः सवनं तेजस्तेजः प्रातः सवनं तेज एवैव तेजः प्रातः सवनं तेज एव प्रातः सवनमिति प्रातः सवनं तेज एवैव तेजस्तेज एव प्रातः सवन एव तेजस्तेज एव प्रातः सवने एव प्रातः सवन एवैव प्रातः सवन आत्मन्नात्मन् प्रातः सवन एवैव प्रातः सवन आत्मन् प्रातः सवन आत्मन्नात्मन् प्रातः सवन आत्मन् धत्ते धत्त आत्मन् प्रातः सवन आत्मन् धत्ते प्रातः सवन इति प्रातः सवने आत्मन् धत्ते धत्त आत्मन्नात्मन् धत्त उक्थमुक्थं धत्त आत्मन्नात्मन् धत्त उक्थम् धत्त उक्थमुक्थं धत्ते धत्त उक्थं वाचि वाच्युक्थं धत्ते धत्त उक्थं वाचि उक्थं वाचि वाच्युक्थमुक्थं वाचीतीति वाच्युक्थमुक्थं वाचीति वाचीतीति वाचि वाचीत्याह हेतु वाचि वाचीत्याह हेतीत्याह माध्यन्दिनं माध्यन्दिनमाहेतीत्याह माध्यन्दिनम् आह माध्यन्दिनं माध्यन्दिनमाहाह माध्यन्दिन गोसवन गोसवनं माध्यन्दिन। नमः। माध्यन्दिनगो सवनं माध्यन्दिनगो सवनगो सवनं माध्यन्दिनं माध्यन्दिनगो सवनं प्रतिकीर्य प्रतिकीर्य सवनं माध्यन्दिनं माध्यन्दिनगो सवनं प्रतिकीर्य सवनं प्रतिकीर्य प्रतिकीर्य सवनगो सवनं प्रतिकीर्य चत्वारि चत्वारि प्रतिकीर्य सवनगो सवनं प्रतिकीर्य चत्वारि प्रतिकीर्य चत्वारि चत्वारि प्रतिकीर्य प्रतिकीर्य चत्वार्येतान्येतानि चत्वारि प्रतिकीर्य प्रतिकीर्य चत्वार्येतानि प्रतिकीर्येति प्रतिकीर्य चत्वार्येतान्येतानि चत्वारि चत्वार्येतान्यक्षराण्यक्षराण्येतानि चत्वारि चत्वार्येतान्यक्षराणि एतान्यक्षराण्यक्षराण्येतान्येतान्यक्षराणि चतुष्पदा चतुष्पदाक्षराण्येतान्येतान्यक्षराणि चतुष्पदा चतुष्पदा चतुष्पदाक्षराण्यक्षराणि चतुष्पदा त्रिष्टुप् त्रिष्टुप् चतुष्पदाक्षराण्यक्षराणि चतुष्पदा त्रिष्टुप् चतुष्पदा त्रिष्टुप् त्रिष्टुप् चतुष्पदा चतुष्पदा त्रिष्टुप् त्रैष्टुभं त्रैष्टुभं त्रिष्टुप् चतुष्पदा चतुष्पदा त्रिष्टुप् त्रैष्टुभं चतुष्पदे चतुः पदा त्रिष्टुप् त्रैष्टुभं त्रैष्टुभं त्रिष्टुप् त्रिष्टुप् त्रैष्टुभं माध्यं दिनं त्रैष्टुभं त्रिष्टुप् त्रिष्टुप् त्रैष्टुभं माध्यं दिनं त्रैष्टुभं माध्यं दिनं त्रैष्टुभं त्रैष्टुभं माध्यं दिनगो सवनगो सवनं माध्यं दिनं त्रैष्टुभं त्रैष्टुभं माध्यं दिनगो सवनं माध्यं दिनगो सवनगो सवनं माध्यं दिनं दिनगो सवनं माध्यं दिने सवनं माध्यं दिनगो सवनं माध्यं दिने माध्यं दिने सवनगो सवनं माध्यं दिन एवैव माध्यं दिने सवनगो सवनं माध्यं दिन एव माध्यं दिन एवैव माध्यं दिन एव सवने सवन एव माध्यं दिन एव सवने सवने सवन एवैव सवने प्रतिघरे प्रतिघरे सवन एवैव सवने प्रतिघरे सवने प्रतिघरे प्रतिघरे सवने सवने प्रतिघरे छन्दागोसि छन्दागोसि प्रतिघरे सवने सवने प्रतिघरे छन्दागोसि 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 प्रतिघरे प्रतिघरे छन्दागोसि सगोसं छन्दागोसि प्रतिघरे प्रतिघरे छन्दागोसि सं प्रतिघर इति प्रतिघरे छन्दागोसि सगोसं छन्दागोसि छन्दागोसि सम्पादयति पादयति सं छन्दागोसि छन्दागो सम्पादयति सम्पादयति पादयति सगो सम्पादयत्यथो अथो पादयति सगो सम्पादयत्यथो पादयत्यथो अथो पादयति पादयत्यथो इन्द्रियमिन्द्रियमथो पादयति पादयत्यथो इन्द्रियम् अथो इन्द्रियमिन्द्रियमथो अथो इन्द्रियं वै वा इन्द्रियमथो अथो इन्द्रियं वै अथो इत्यथो इन्द्रियं वै वा इन्द्रियमिन्द्रियं वै त्रिष्टुक् त्रिष्टुक् वा इन्द्रियमिन्द्रियं वै त्रिष्टुक् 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 वै वै त्रिष्टुगिन्द्रियमिन्द्रियं त्रिष्टुक् वै वै त्रिष्टुगिन्द्रियं त्रिष्टुगिन्द्रियमिन्द्रियं त्रिष्टुक् त्रिष्टुगिन्द्रियं माध्यं दिनमिन्द्रियं त्रिष्टुक् त्रिष्टुगिन्द्रियं माध्यं दिनम् माध्यं दिनमिन्द्रियमिन्द्रियं माध्यं दिनगो सवनगो सवनं माध्यं दिनमिन्द्रियमिन्द्रियं माध्यं दिनगो सवनं माध्यं दिनगो सवनगो सवनं माध्यं दिनगो सवनमिन्द्रियमिन्द्रियगो सवनं माध्यं दिनगो सवनमिन्द्रियं सवनमिन्द्रियमिन्द्रियगो सवनगो सवनमिन्द्रियमेवैवेन्द्रियगो सवनगो सवनमिन्द्रियमेव आक्रानक्रानाक्रानुभाजे वाज्यक्रानाक्रानुभाजे क्रानुवाजी वाज्यक्रानक्रानुवाजी पृथिवीं पृथिवीं वाज्यक्रानक्रानुवाजी पृथिवीं वाजे पृथिवीं पृथिवीं वाजे वाजे पृथिवीमग्निमग्निं पृथिवीं वाजे वाजे पृथिवीमग्निं पृथिवीमग्निमग्निं पृथिवीं पृथिवीमग्निं युजं युजमग्निं पृथिवीं पृथिवीमग्निं युजम् अग्निं युजं युजमग्निमग्निं युजमकृता कृत युजमग्निमग्निं युजमकृता युजमकृता कृत युजं युजमकृत भाजी भाज्यकृत युजं युजमकृत भाजी अकृत भाजे भाज्यकृता कृत भाज्यर्वार्वा भाज्यकृता कृत भाज्यर्वा। वाद्यर्वार्वावादी वाद्यर्वार्वावादी वाद्यर्वा आक्राणक्राणाक्राणुभाजी वाद्यक्राणाक्राणुभाजी वाद्यन्तरिक्षमन्तरिक्षं वाजी वाद्यन्तरिक्षं वायुं वायुमन्तरिक्षं वाजी वाद्यन्तरिक्षं वायुम् अन्तरिक्षं वायुं वायुमन्तरिक्षमन्तरिक्षं वायुं युजं वायुमन्तरिक्षमन्तरिक्षं वायुं युजम् वायुं युजं युजं वायुं वायुं युजमकृताकृतयुजं वायुं वायुं युजमकृता कृतयुजं युजमकृतभाजे भाज्यकृतयुजं युजमकृतभाजे भाजी भाज्यकृताकृतभाज्यर्वार्वा भाज्यकृताकृतभाज्यर्वा भाज्यर्वार्वा भाजे भाज्यर्वाद्यान्द्यामर्वा भाजी भाज्यर्वाद्या भाद्यान्द्यामर्वार्भाद्यां भाजी भाजी द्यामर्वार्भाद्यां भाजी भाजे भाजे द्यान्द्यां भाज्या भाजे द्यान्द्यां भाज्या भाज्या भाजी भाज्याक्रगस्ता क्रगस्ता भाजी भाज्याक्रगस्ता क्रगस्त सूर्यमक्रगस्ता क्रगस्त सूर्यम् सूर्यमक्रगुस्ता क्रगुस्त सूर्यं युजं युजगो सूर्यमक्रगुस्ता क्रगुस्त सूर्यं युजम् सूर्यं युजं युजगो सूर्यं युजमकृताकृतयुजगो सूर्यं युजमकृता कृताकृतयुजं युजमकृतभाजी भाज्यकृतयुजं युजमकृतभाजी भाजे भाज्यकृताकृतभाज्यर्वार्वा भाज्यकृताकृतभाज्यर्वा भाज्यर्वार्वा भाजी भाज्यर्भाग्निरग्निरर्वा भाजी भाज्यर्भाग्निः अर्वाग्निरग्निरर्वार्वाग्निस्ते ते अग्निरर्वार्वाग्निस्ते अग्निस्ते ते अग्निरग्निस्ते वाजिन् वाजिन् ते अग्निरग्निस्ते वाजिन् वाजिन् ते ते वाजिनयुं युं वाजिन् ते ते वाजिनयुं वाजिनयुं युं वाजिन् वाजिनयुं अन्मनयुं वाजिन् वाजिनयुं अनु युं युं अनुत्तात्तानयुं युं अनुत्ता अनुत्वात्वान्मनुत्वात्वान्मनुत्वा तारभेरभा आरभेरभ आरभे स्वस्ति स्वस्तिरभ आरभे स्वस्ति स्वस्ति स्वस्तिरभेरभे स्वस्ति मा स्वस्तिरभेरभे स्वस्ति मा स्वस्ति मा स्वस्ति स्वस्ति मासगो सम्मा स्वस्ति स्वस्ति मासं मासगो सम्मा मा सम्पारय पारय सम्मा मा सम्पारय सम्पारय पारय सगो सम्पारय वायुर्वायुः पारय सगो सम्पारय वायुः पारय वायुर्वायुः पारय पारय वायुस्ते ते वायुः पारय पारय वायुस्ते वायुस्ते ते वायुर्वायुस्ते वाजिन् वाजिन् ते वायुर्वायुस्ते वाजिन् ते वाजिन वाजिन् ते ते वाजिनयुं युं वाजिन् ते ते वाजिनयुं वाजिनयुं युं वाजिन् वाजिनयुं अन्मनयुं वाजिन् वाजिनयुं अनु अन्मनयुं युं अनुत्तात्मानयुं युं अनुत्ता त्वान्मनुत्वात्वान्मनुत्वा तारभेरभा तारभे आरभेरभ आरभे स्वस्ति स्वस्तिरभ आरभे स्वस्ति स्वस्ति स्वस्तिरभेरभे स्वस्ति मा स्वस्तिरभेरभे स्वस्ति मा स्वस्ति मा स्वस्ति स्वस्ति मासगो सम्मा स्वस्ति स्वस्ति मासं मासगो सम्मा मा सम्पारय पारय सम्मा मा सम्पारय सम्पारय पारय सगो सम्पारयादित्य आदित्यः पारय सगो सम्पारयादित्यः. వేద పండితులకు ఒక ప్రార్థన. అక్కడ కూర్చున్న వేద పండితులు కూడా ఇక్కడ అందరూ ఇక్కడే కూర్చోవలసిందిగా ప్రార్థిస్తున్నారు. వాళ్ళందరూ కూడా ఇక్కడ కూర్చుంటే బాగుంటుందని కోరిక. ఆ వెనకాల కూర్చోవద్దని కోరిక. కాబట్టి వారందరూ కూడా దయచేసి ఈ సభా బయట కూడా చాలామంది ఉన్నారు. మరి ఫోటో మరి తిరుమల వారు వీళ్ళంతా అడుగుతున్నారు. 50 మంది 30 మంది ఇక్కడ చెప్తున్నారు. మరి ఎంతమంది సత్కారం అన్నారంటే ఇది బాగోలేదు కదా. ఇది చెప్పడానికి అందరూ మొహమాట పడుతున్నారు. పెద్దవాళ్ళు మిమ్మల్ని మేము అనలేరు ఎవరు కూడా. మరి అందరూ కూడా మానవతా దృక్పథంగా గ్రహించాలి. సభ అంటే అందరూ కూడా ఎదురుకొచ్చి చక్కగా కూర్చుంటే అది ఒక నిండుగా సభ అలంకారంగా ఉంటుంది, శోభాయమానంగా ఉంటుంది వేదశాస్త్ర పండితుల చేత. మరి తిరుమల వారికి ఫోటో పెట్టినప్పుడు 30 మంది 40 మంది ఫోటో పెడితే వారు బాగుండదు. ఇవన్నీ కూడా మీరు గ్రహించండి. వినవి ఇదంతా కూడా మేము వినయంతో ప్రార్థిస్తున్నాం. సభవారు మిమ్మల్ని ఏదో అని కాదు, మీరంటే మాకు గౌరవం. సరే సరిపోతుందా? అదే సరే. ఓం ప్రాజాపత్యేనైవ యజ్ఞేన యజతే కామప్రేణ ధర్మానమేవ గచ్చతి తస్య రూపేణ పురస్తాత్ ప్రాజాపత్యమృషభంతో పరం బహురూపమాలభతే సర్వేభ్యః కామేభ్యః సర్వస్యాప్తి సర్వస్య నిత్యై సర్వమేవ తేనాప్నోతి సర్వం జయతి యోऽశ్వమేధేన యజతే లోకేనమేవం వేద. కాస్త ఇతర వేదాలు ఋగ్వేదం వారు ఎవరైనా ఉంటే ఒకసారి మైక్ తీసుకుని ఋగ్వేదం చెప్పాల్సిందిగా ప్రార్థిస్తున్నాం. ఉన్నారా ఋగ్వేదులు? ఉన్నారు. ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. యుంజంతే ప్రథమారుషం చరంతం పరితస్థుషాః రోచంతే రోచనాదివి యుంజంత్యస్య కామ్యా హరి విపక్షసారథే శోణాధృష్ణో ధ్రువహాసా కేతుం కృణ్వన్నా కేతవే పేషో మర్యా అపేషసే సభుషద్భిరజాయథాః ఆదః స్వధామను పునర్గర్భత్వమేరిరే దధానానామాయజ్ఞియం వీలుచేదారుజత్నుభిర్గుహాతదింద్రవह्నిభిः అవిందవుశ్రియా అను దేవయంతో యథా మతిమచ్చా వితత్వా సుంగిరాः మహామానుషతశ్రుతం ఇంద్రేణ సంహిదృక్షాసే సంజగ్మానో అభిభ్యుషా మందూసా మానవర్చసా అనవద్యేరభిత్యోభిర్మఖः సహస్పదర్శతి గణేరింద్రస్య కామ్యైः అతః పరజ్మన్నాగాహి దివో వా ఆరోచనాదధి సమస్మిన్ రుञ्जते గిరాः ఇతో వా ఆసాతిమీమాహే దివో వా పార్థివాదధి ఇంద్రం మహో వా రజాసः घृतवाति भुवानानामभिश्रयोर्वे पृथ्वीमातदुःखे सुपेशासां द्यावा पृथिवी वरुणस्य धर्मानाविष्कापिते अजरे भूरिरेतसाम् असश्चन्ते भूरिधारे पयस्वते घृतं दुहाते सुकृते शुचिव्रते राजन्ते अस्य भुवानस्य रोदसी अस्मे रेतस्सिञ्चतं यन्मनुर्हितं यो वा मृजवे क्रमाणाय रोदसी मर्तो ददाशाधिशने ससाधते प्रप्रजाभिर्जायते तन्मानस्परे युवो शिक्ता विशोरूपाणि सव्राता घृतेन द्या वा पृथिवी अभिवृते घृतश्रिया घृतपृचा घृतावृथा उर्वे पृथ्वी होतृवूर्ये पुरोहिते ते यद्विप्रा ईलते सुम्नमिष्टये मधुनो द्या वा पृथिवी मे मिक्षितां मधुश्रुता मधुदुःखे मधुव्रते दधाने यज्ञं द्रवीणं च देवतामहिश्रवो वाजामस्मे सुवीर्यम् ऊर्जन्नोद्योश्च पृथिवी च पिन्वतां पिता माता विश्वविदा सुदंसासां संरराणे रोदासी विश्वशम्भुवासनिं वाजं रयिमस्मे समिन्वताम् स्वरूपकृत्नुमूतये स्वरूपकृत्नुमिति स्वरूपाकृत्नुम् ऊतये सुदुःखामिव गोदुहे सुदुःखामिवेति सुदुःखाम् इव गोदुह इति गोदुहे जुहोमसित्यविद्यवि त्यविद्यवीतित्यविद्यवि उपानः। नः सवानां सवनागाहि आगाहि गहि सोमस्य सोमस्य सोमपाः सोमपाः पिबा सोमपा इति सोमपाः पिबेति पिबा गोदा इत्रेवताः रेवतो मदाः मद इति मदाः अथा ते ते अन्तामानां विद्यामा सुमतीनां सुमतीनामिति सुमतीनां मानाः नो अतिक्यः क्य आगाहि आगाहि गहीति गहि परे एहि इहि विक्रमस्त्रोतम् अस्त्रोतमिन्द्रम् इन्द्रं पृच्छा विपश्चितमिति विपश्चितं यस्ते सखिभ्य आवरं सखिभ्य इति सखिभ्यः आवरं वरमिति वरम् उत ब्रुवन्तु नः नो निदाः निदोनिः निरन्यताः अन्यतश्चित् चिदारता आरतेत्या आरता तथा ना इन्द्र इद्दुवाः दुव इति दुवाः उतनाः नः सुभगान् सुभगान् अरिः सुभगानिति सुभगान् अरिर्वोचेयुः वोचेयुर्तस्मा तस्म कृष्टयाः कृष्टय इति कृष्टयाः स्यामेत् इन्द्रस्य शर्मणीति शर्माणि ये इमाशुम् आशुमाशवे आशवे भर यज्ञश्रियं नृमादानं यज्ञश्रियमिति यज्ञश्रियं नृमादानमिति नृमादानं पतयन्मन्दयत् मन्दयत्साकम् अस्य पीत्वा शतक्रतो घणो वृत्राणामभवः अभव इत्याभवः प्रावाह आवो वाजेषु वाजिनं तं त्वा वाजेषु वाजिनं वाजयामः शतक्रतो इति शतक्रतो धनानामिन्द्र सातये इति सातये यः यो रायो ओमनीः अवनिर्महान् सुपारः सुपारः सुपार इति सुपारः सुन्वतः सखा सखेति सखा तस्मा इन्द्राय गायतेति गायता। ओम स्वस्ति। शुक्लयजुर्वेदం వారు. मधेर्भवन्तु वयज्ञो राष्ट्रे जागृयाम पुरोहिताः वाजस्येदं प्रसव आबभूवेमा च विश्वा भुवनानि सर्वतः शनेभिराजा परियाति विद्वान् रयं पुष्टिं वर्धयामानो अस्मे क्षेमां रासवस्य श्रिये दिवाभिमा च विश्वा भुवनानि सम्राट् अधिच्छन्दन्धापयति प्रजानन् स नो रयज्ञा सर्वावीरन्नियच्छत् अग्ने अच्छावदेवनप्रदीनः सुमना भव यच्छत्मस्सधिपदासि सोमज्ञराजा नमवासेऽग्निमन्वाराभामहे आदित्यं विष्णुं ब्रह्माणं च बृहस्पतिं यच्छत्वर्यमा प्रभूषा प्रसरस्वती प्रवाग्देवी ददातु नः अर्यमणं बृहस्पतिमिन्द्रं दानाय चोदया वाचं विष्णुज्ञे सरस्वतीज्ञे सवितारं च वाजिनम् अर्यत्वा सवितुः प्रासावेश्विनोर्बाहुभ्यां ओष्णाहस्ताभ्यां वाचो यन्दुर्ये दुर्यं दधामि। बृहस्पतिर्। अभिषिञ्चामि। చెప్పండి. ఓం ఆమంద్రైర్మంద్రైరామంద్రైరింద్రేంద్ర మంద్రైరామంద్రైరింద్ర మంద్రైరింద్రేంద్ర మంద్రైర్మంద్రైరింద్ర హరిభిర్హరిభిరింద్ర మంద్రైర్మంద్రైరింద్ర హరిభిः ఇంద్ర హరిభిర్హరిభిరింద్రేంద్ర హరిభిర్యాహి యాహి హరిభిరింద్రేంద్ర హరిభిర్యాహి హరిభిర్యాహి యాహి హరిభిర్హరిభిర్యాహి మయూర రోమభిర్మయూర రోమభిర్యాహి హరిభిర్హరిభిర్యాహి మయూర రోమభిः హరిభిరితి హరిభిः యాహి మయూర రోమభిర్మయూర రోమభిర్యాహి యాహి మయూర రోమభిः మయూర రోమభిరితి మయూర రోమభిः मा त्वा त्वा मा त्वा के त्वा मा त्वा के त्वा त्वा के चित् चित् के त्वा त्वा के चित् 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 के चिन्निनि चित् के चिन्नि चिन्निनि चित् चिन्नियमन्यमन्नि चित् चिन्नियमन् नियमन्यमन्नि नियमन्विं नियमन्नि नियमन्विं यमन्विं नियमन्यमन्विन्ननवीयमन्यमन्विन्न विन्न विन्न पाशिनः पाशिनो न विं विन्न पाशिनः न पाशिनः पाशिनो न पाशिनोत्यति पाशिनो न पाशिनोति पाशिनोत्यति पाशिनः पाशिनोति धन्वेव धन्वेवाति पाशिनः पाशिनोति धन्वेव अति धन्वेव धन्वेवात्यति धन्वेव ताग्स्तान् धन्वेवात्यति धन्वेव तान् धन्वेव ताग्स्तान् धन्वेव धन्वेव तां इहि तान् धन्वेव धन्वेव तां इहि तावेति धन्व इव तां इहि ताग्स्तां इहि इहेते। वैदेहो बहुदक्षिणेन यज्ञेन तत्र गुरुपञ्चालानां ब्राह्मणा अभिसमेता बभूवस्तस्य जनकस्य वैदेहस्य विजिज्ञासा बभूव कस्विदेषां ब्राह्मणानामनूचानतमयि सह गवाग्ने सहस्रमवरोध दश दश पादा एकैकस्या शृङ्गयोराबद्धा बभूवुः। हरिः ॐ। సామవేదం. దేవో ద్రవిణోదాః పూర్ణం వేవష్వాసీతం ఉద్వాసించా ధ్వాముపవాపృణధ్వం ఆదిద్వో దేవ ఓహతే ఇడా భా ఓ డా ప్రైత బ్రహ్మణస్పతి ప్రాదాయివియే తోసోనృతా అచ్చా వాయిరాం నర్యం ఇందిరాధా ఆసాం దేవా యాజ్ఞాం నాయా ఔహవా. ओताये तिष्ठा देवो न सविता ऊर्ध्वो वा स्यासनिता यादाञ्जिभिः वाघाद्भिः वेवे वायामा हाय डा प्रयोराया शताये मर्तयस्ते वासो दाशत् सवीरान्धा ताग्न ऊर्थशंसिनं मनासाः स्रापोषाय नाम ओये दा अहमस्मि प्रथमजा ऋतास्या हौ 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 सेतुंस्तर दुस्तरान् अक्रोधेन क्रोधम् हौ हौ पूर्वं देवेभ्यो अमृतस्य नाम हौ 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 सेतुंस्तर दुस्तरान् श्रद्धया हौ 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 यो मा ददाति स इदे वमावात् हौ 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 सेतुंस्तर दुस्तरान् सत्येनानृत। सत्येनानृतं सत्येनानृतं हौ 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 अहमन्नमन्नमदन्तमात्मे हौ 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 वा एषा गतिः एषा गतिः एषा गतिः एतदमृतम् एतदमृतम् एतदमृतं स्वर्गच्छ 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 ज्योतिर्गच्छ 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 सेतुंस्तीर्त्वा चतुराः। ॐ అథర్వవేదం 3 నిమిషాలు మాత్రం. అథర్వవేదం 3 నిమిషాలు దయించి, ప్రసంగం ఉంది శాస్త్రి గారిది, కొద్దిగా దయించి 3 నిమిషాలు మాత్రమే చెప్పండి. ॐ इन्द्रस्य यामहे दृशत्कृमेर्विश्वस्य तरहाणि तया विनश्मि सङ्क्रमेन्दृशदा खल्वाौ इव दृष्टमदृष्टामदृहमथो कुरोरो मदृहम् अल्गण्डोन् सर्वान् छलुनान् कृमीन् वचासाजम्भयामसि अल्गण्डोन् हन्मि महता वधेन धूना अधूना सा अभूवन् शिष्टानशिष्टान्नितीरामि वाचा यथा कृमीणां न कीरुच्छिषादै अन्वान्त्रियं शीर्षण्या अमथो पार्ष्टेयं कृमीनो अवस्कवं यद्भरं कृमीन् वचासाजम्भयामसि ये कृमायः पर्वतेषु वनेष्वोषाधीषु पशुष्वप्स्वा अन्तः ये अस्माकं तन्वामाविविशः सर्वं दद्धर्मिजनेमकृमीणाम् इन्द्राजुषस्व प्रवहायाहि शूरहरिभ्यां पिबा सुतस्यामदेरिहमधोऽस्य गानश्चारुर्मदाय इन्द्राजठरं नव्यो न पृणस्वमधोर्दिवो न अस्य सुतस्य स्वा अर्णोपत्वा मदाः सुवाचो इन्द्रस्तु राशान्मित्रो वृत्रं जघानायतीर्न बिभेदबलं भृगुर्न सहे शत्रून्मदे सोमस्य आत्वा विशन्तु सुतासा इन्द्र पृणस्वा कुक्षी विड्ढिचक्रधये ह्यानाः श्रुतिहमङ्गिरो मेजुषस्वेन्द्रस्वयुग्भिर्मत्स्वेह महेरणाय इन्द्रस्यनुप्रावोचं वीर्याणि यानि चकार प्रथमानि वज्री अहन्न हिमन् वपस्तादर्धप्रभक्षणाभिनत्पर्वतानाम् अहन्न हिं पर्वतेषु श्रियाणन्त्वष्टास्मै वज्रं स्वर्यन्तदक्षा वाश्रा इव धेनवस्यन्दामाना अञ्जः समुद्रमवाजग्मुरापाः वृषायमाणो अवृणीत सोमन्त्रिकदृकेष्वपिबत्सुतस्य आसायाकं मघवा दत्तवज्रमहन्नेनं प्रथमजामहीना. ఇప్పుడు మన గురువులు సద్గురువులైనటువంటి